पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्ष्य ननुकुर्याम विश्वं शान्तिसमन्वितम्। नमः सर्वेभ्यः। संस्कृतभारत्याः अद्यतनकार्यक्रमे अन्तर्जालमाध्यमेन उपस्थितेभ्यः सर्वेभ्यः दर्शकेभ्यः स्वागतं व्याहरामि। अहं परिमला वासुकी। अयोध्यायां राममन्दिरस्य उद्घाटनोत्सवम् अधिकृत्य अमेरिका केनडा देशयोः संस्कृतभारती सङ्घटनं द्विसप्ताहात्मकं रामतत्त्वप्रकाशकम् उपक्रमम् आचरति। कार्यप्रकल्पेऽस्मिन् श्रीरामस्य चरित्रम् आधारीकृत्य संस्कृतगीतानां शिक्षणं, प्रतिदिनं संक्षेपरामायणस्य पारायणं, प्रतिदिनं कथामालायां रामायणात् उद्घृतानां कथानां श्रवणं, रामायणस्य आधारेण प्रश्नोत्तरक्रीडा इत्यादयः भागाः आसन्। अस्य बहुअङ्गीकार्यक्रमस्य समारोपः अद्य रामो विग्रहवान् धर्मः इत्यनेन भाषणेन क्रियते। वक्तृत्वेन इमां सभाम् अलङ्करोति विद्वान् श्री सोति नागराचार्यः इति महते मोदाय। महोदय स्वागतं। नागराचार्यः व्याकरणाचार्यः, दीर्घकालात् संस्कृतभारत्याः मार्गदर्शकः च। वक्तृपरिचयं कारयितुम् अहं वंशीकृष्णमहोदयां निवेदयामि। तत्पूर्वं रामनाथमहोदयः गीतं गायति। विवरे रामरसं रसने विवरे रसने पिबरे रामरसं पिबरे रामरसं रसने पिबरे रामरसं पिबरे रामरसं रसने पिबरे रामरसं पिबरे रामरसं जनन मरण भय शोक विदूरं जनन मरण भय शोक विदूरं जनन मरण भय शोक विदूरं सकल शास्त्र निगमागमसारं जनन मरण भय शोक विदूरं सकल शास्त्र निगमागमसारं पिबरे रामरसं रसने पिबरे रामरसं पिबरे रामरसं रसने पिबरे रामरसं
शुद्ध परमहंस आश्रम गीतम् शुद्ध परमहंस आश्रम गीतं शुद्ध परमहंस आश्रम गीतं शुद्ध परमहंस आश्रम गीतं सुख शौनक कौशिक मुख पीतं शुद्ध परमहंस आश्रम गीतं शुक शौनक कौशिक मुख पीतं पिबरे रामरसं रसने पिबरे रामरसं पिबरे रामरसं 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 नमस्सर्वेभ्यः। महामहोपाध्यायः विद्वान् श्री सोमपुर तिप्पाभट्ट नागराजवर्यः कर्नाटकराज्यस्य चिक्मङ्गळूरुजानपदे सोमपुरग्रामे जातः। उच्चमहाविद्यालये अध्ययनसमाप्तेः परं महोदयः कृष्णयजुर्वेदं ऋग्वेदं च अधीतवान्। व्याकरणवेदान्तादीनि शास्त्राणि अपि अधिगतवान्। नागराजमहोदयः श्री चामराजेन्द्र संस्कृतमहाविद्यालये उपत्रयस्त्रिंशानि वर्षाणि यावत् व्याकरणशास्त्रम् अध्यापितवान्। अधुना उद्योगात् निवृत्तः, परं कार्यात् न। अद्यत्वे स्वग्रामे अध्ययनम्, अध्यापनं, लेखशास्त्रप्रकाशनम् इत्यादिषु व्यापृतः अस्ति नागराचार्यः। अनेन विदुषा संस्कृतक्षेत्रयोः अनेकानि महत्कार्याणि साधितानि। वेदविद्यायाः दृढप्रतिष्ठाम् उद्दिश्य बेङ्गळूरुनगरे वेदपारायणप्रतिष्ठानम् इति संस्थाम् आरब्धवान्। नागराजवर्यस्य मार्गदर्शनेन सायनभट्टभास्कराभ्यां विरचितस्य कृष्णयजुर्वेदभाष्यस्य कन्नड अनुवादः मुद्रितः। धातुरूपप्रकाशिका अपि चतुर्भागात्मिका प्रकाशिता। अस्माकं सर्वेषां गर्वस्य विषयः यत् नागराचार्यः संस्कृतभारतीसङ्घटनस्य आप्रादुर्भावादेव मार्गदर्शकः वर्तते। अनेकानि पारितोषिकाणि, बह्वीः पदवीः च प्राप्तवतः नागराचार्यस्य यशःकायः सुविशालः। शृङ्गगिरे गणपतिवाक्यार्थसभा, शिरसि स्वर्णवल्ली शास्त्रगोष्ठी इत्यादिषु प्रसिद्धुषु शास्त्रपरिषत्सु महोदयेन भागः ऊढः। शृङ्गगिरिशारदापीठादिभ्यः जगद्गुरुभारतीतीर्थस्वामिभ्यः सुवर्णाङ्गुलीयकं प्राप्तवान्। मैसूरुनगरस्य अवधूतदत्तपीठस्य शास्त्रनिधिः इति उपाधिः, भारतसर्वकारस्य महामहोपाध्यायः इति पदवी, भारतीयविद्याभवनस्य व्यासज्योतिर्नामकः पुरस्कारः च उल्लेखनीयाः सत्काराः अनेन विद्वज्जलेन प्राप्ताः। तथैव व्याकरणप्रवरः इति बिरुदमपि एनम् अलङ्करोति। न केवलं शास्त्रेषु वेदान्तेषु च एव महोदयस्य प्रावीण्यम्, अपि तु काव्येषु अपि तस्य प्रीतिः। आदिकाव्ये रामायणे विशेषभक्तिः आदरः च। अतः एव रामायणज्ञानामृतं महोदधौ विद्यमानि संस्काररत्नानि समाजाय वितरितुं श्री वाल्मीकिरामायणप्रसारणपरिषदं प्रतिष्ठापितवान् महोदयः। भारतीयसनातनसंस्कृतेः इतिहासभूतस्य एतस्य महाकाव्यस्य
एकैकां पङ्क्तिं गभीरतया अधीत्य महोदयः अनेकानि भाषणानि कृतवान् अस्ति। एतादृशः पण्डितः अस्मान् अद्य बोधयति इति महतः सन्तोषस्य विषयः। रामो विग्रहवान् धर्मः इति विषयकम् उद्बोधनं महोदयः कुर्यात् इति सविनयं निवेदयामि। ॐ यामृषयो मन्तकृतो मनीषिणः अन्वैच्छन् देवास्तपसाश्रमेण तान् देवीं वाचगुं हविषा यजामहे सा नो दधातु सुकृतस्य लोके। चत्वारि वाक्परिमिता पदानि तानि विदुर्ब्राह्मणा ये मनीषिणः गुहात्रीणि निहितानेऽङ्गयन्ति तुरीयं वाचो मनुष्या वदन्ति। ॐ शान्तिः शान्तिः शान्तिः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। श्रीरामचन्द्र परब्रह्मणे नमः। विश्वस्य सर्वेषां आस्तिकबन्धूनां सविधे भारतदेशे कर्नाटकराज्ये सोमपुरक्षेत्रे स्थितस्य श्रीदत्ताश्रमस्य अध्यक्षेण दत्तपादुकासेवकेन सोतिनागराजेन कृता श्रीरामचन्द्र परब्रह्मस्मरणपूर्विका विज्ञप्तिः। मान्याः भारतदेशे सरयूनदीतटे विराजमाने पुण्यतमे अयोध्याक्षेत्रे प्रवर्तिष्यमाणे श्री बालराम प्राणप्रतिष्ठा महोत्सवे मदीयेन भाग्योदयेन संप्राप्तं मर्यादा पुरुषोत्तमस्य भगवतः श्रीरामचन्द्रस्य अनन्तकल्याणगुणगणस्य पुण्यस्मरणं विधाय कृतार्थो भवितुम् इच्छामि। रामो विग्रहवान् धर्मः इति श्रीमद्वाल्मीकीयरामायणे स्थितं वचनरत्नं। विग्रहपदस्य शरीरम् इत्यर्थः। वाक्यस्य मध्ये स्थितं विग्रहवान् इति पदं धर्मे रामे च अन्वयं लभते। श्रीरामः कीदृशः, विग्रहवान् धर्मः कः इति प्रश्नद्वयस्यापि इदम् उत्तररूपं वाक्यम्। अमूर्तः धर्मः यदि शरीरं गृह्णाति तदेव श्रीरामस्य स्वरूपम् इति वचनस्य तात्पर्यम्। अस्मिन् वाक्ये धर्मपदस्य किं तात्पर्यम्? धर्मो विश्वस्य जगतः प्रतिष्ठा इति वचनम् अत्र स्मर्तव्यम्। धर्मः कृत्स्नं प्रपञ्चं धारयति इत्यर्थः। अपि च अत्र धर्मपदेन विश्वधर्मः गृहीतव्यः। धर्मो द्विविधः,
सामान्यधर्मः विशेषधर्मः इति। सामान्यधर्मः एव विश्वधर्मः। तत्र अयं सामान्यधर्मः कृत्स्ने अपि प्रपञ्चे अन्वयं लब्धुम् अर्हति। भूमण्डले स्थितः नरनारीस्तोमः यं धर्मम् अनुतिष्ठन्ति पालयन्ति स खलु विश्वधर्मः। अनेन विश्वधर्मेण जगतः स्थितिः। अयं विश्वधर्मः कीदृशः, कथञ्च ज्ञातव्यः? अत्र इदमुत्तरम्। सः प्रवृत्तिरूपः। सा प्रवृत्तिः मानवानां द्विधा लक्ष्यते, वाचा व्यवहारेण च। यां भाषान्तरे स्पीच बिहेवियर इति सज्जनाः प्रवदन्ति। सामान्यधर्मस्य अथवा विश्वधर्मस्य इदं रूपद्वयम्। इदम् उभयं यदा शुभ्रं भवति तत्र विश्वधर्मः उल्लसति। श्रीरामचन्द्रः रूपद्वययुक्तस्य विश्वधर्मस्य विग्रहः इति आद्यवाक्यस्य महातात्पर्यम्। विनयः, सत्यवचनं, परोपकारः, मैत्री, वाङ्माधुर्यम्, अनसूयत्वं, गुणग्रहणं, मनःप्रसादः, परेङ्गितग्रहणं, अपिशुनता, भूतदया इत्यादयः मानवे स्थिताः मानवस्य विश्वधर्मानुष्ठानस्य व्यञ्जकाः। श्रीरामे इमे अन्ये च बहवः गुणाः विलसन्ति स्म इति सः विग्रहवान् धर्मः एव खलु। वाल्मीकीये श्रीमद्रामायणे श्रीरामस्य गुणगणाः सुविस्तरं प्रतिपादिताः। श्रीमद्रामायणस्य निर्माणमेव प्रपञ्चं प्रति कल्याणगुणगणबोधनार्थम्। एवं हि वाल्मीकीयः प्रस्तावः श्रीमद्रामायणस्य। कोन्वस्मिन् साम्प्रतं लोके गुणवान्। अस्य सूत्रभूतस्य प्रश्नस्य उत्तरमेव विस्तृतं श्रीमद्रामायणं 24 रूपम्। देवर्षेः नारदस्य भगवतः वाल्मीकिमहामुनेश्च संवादतात्पर्यम् अपि लोकान् प्रति गुणगणानुष्ठानबोधनम् एव। अत एव भगवन्तं श्रीरामचन्द्रं विश्वधर्मानुष्ठानं कुर्वन्तं केन्द्रीकृत्य श्रीमद्रामायणं विस्तृततया प्रणीतम्। भगवतः श्रीरामचन्द्रस्य धर्ममूर्तित्वं श्रीमद्रामायणे सर्वत्र प्रकटीकृतम्। तदिदं काण्डक्रमेण परिशीलनम् अर्हति।
यद्यपि सर्वेष्वपि काण्डेषु इदं विपुलम् उपलभ्यते, तथापि अस्मिन् प्रवचने कांश्चिदेव विलोकयाम। बालकाण्डम्। श्रीमद् रामायणे बालकाण्डे अयोध्यावर्णनं, दशरथस्य शासनं, सन्तानप्राप्तये अश्वमेधयागानुष्ठानं, श्रीरामादीनां जननं, विश्वामित्रमहर्षिणा यज्ञसंरक्षणार्थं रामलक्ष्मणयोः नयनं, ताटकासंहारः, अहल्योद्धारः, मिथिलायां श्रीरामेण कृतः शिवधनुर्भङ्गः, श्रीरामस्य लक्ष्मणादीनां च विवाहः, परशुरामदर्शनम्, अयोध्यां प्रत्यागमनम् इति प्रस्तुतः काण्डकथासारः। तत्र ताटकासंहारार्थं महर्षिणा विश्वामित्रेण सूचितस्य बालरामस्य इदं वचनं श्रीमद् रामायणे। पितृवचननिर्देशात् पितृवचनगौरवात् वचनं कौशिकस्येति कर्तव्यमविशङ्कया। अनुशिष्टोऽस्म्ययोध्यायां कुरुमध्ये महात्मना पित्रा दशरथेनाहं नावज्ञेयं हि तद्वचः। बालैः ज्येष्ठानां वचनम् आदर्तव्यम् इति हि अत्र नीतिः। एवमेव अग्रे भगवन् श्रोतुमिच्छामि गङ्गां त्रिपथगां नदीं त्रैलोक्यं कथमाक्रम्य गता नदनदीपतिम्। बालानां साधुविषयकं कौतूहलम् अभ्यसनीयम् इति अनेन ज्ञायते। अग्रे च मिथिलायाम् इदमस्ति विश्वामित्रस्य वचः। वत्सरामधनुः पश्य इति राघवमब्रवीत् महर्षेर्वचनाद् रामः यत्र तिष्ठति तद्धनुः मञ्जूषां तामपावृत्य दृष्ट्वा धनुरथाब्रवीत् इदं धनुर्वरं दिव्यं संस्पृशामीह पाणिना यत्नवांश्च भविष्यामि तोलने पूरणेऽपि वा। अत्र विश्वामित्रस्य वात्सल्यं, श्रीरामस्य विनयः वेद्यते। यत्नवान् इति पदम् अत्र अवधेयं भवति। एवमग्रे सीतापरिणयानन्तरं परशुरामस्य दर्शने श्रुत्वा तुजावदग्न्यस्य वाक्यं दाशरथिस्तदा गौरवाद्यन्त्रितकथः पितुराममथाब्रवीत्। ज्येष्ठानां सन्निधौ
समर्थानामपि बालानां वाक्संयमः स्यात् इति अत्र नीतिः वर्तते। अग्रे च अयोध्यां प्रत्यागतः रामः न केवलं दशरथस्य परिवारस्य अपि तु स्वगुणैः सर्वेषां प्रियः अभूत्। रामस्य शीलवृत्तेन सर्वे विषयवासिनः तेषाम् अतियशाः लोके रामः सत्यपराक्रमः। एवं श्रीरामः स्वकीयैः विशिष्टैः गुणैः सर्वलोकप्रियः सञ्जातः। अतः तं यौवराज्ये स्थापयितुं दशरथस्य सङ्कल्पः साधीयान् एव। अयोध्याकाण्डं श्रीरामस्य गुणगणकथनं, श्रीरामपट्टाभिषेकयत्नः, कैकेय्या वरयाचनं, श्रीरामस्य वनवासाङ्गीकारः, प्रजासु श्रीरामस्य अनुरागः, वनप्रस्थानं, गुहस्य मुनीनाञ्च सन्दर्शनं, भरतागमनं, पादुकाप्रदानं, दण्डकारण्यप्रवेश इति अयं काण्डकथासारः। तत्र अस्मिन् काण्डे कैकेय्या वरयाचनं दशरथं प्रति। ततः परमुवाचेदं वरदं काममोहितं वरौ देयौ त्वया देव तदा दत्तौ महीपते। तौ तावदहमद्यैव वक्ष्यामि शृणु मे वचः। अभिषेकसमारम्भः राघवस्योपकल्पितः। अनेनैवाभिषेकेण भरतो मेऽभिषिच्यताम्। यो द्वितीयो वरो देव दत्तः प्रीतेन मे त्वया। तदा देवासुरे युद्धे तस्य कालोऽयमागतः। नवपञ्च च वर्षाणि दण्डकारण्यमाश्रितः। क्षीराजिनधरो धीरो रामो भवतु तापसः। भरतो भजतामद्य यौवराज्यमकण्टकम्। एष मे परमः कामः दत्तमेव वरं वृणे। अद्य चैव हि पश्येयं प्रजान्तं राघवं वने। दुःखक्लिष्टेन दशरथेन किञ्चिदपि नोक्तं। तदा रामम् आमन्त्र्य तं प्रत्येव कैकेयी कथयति। उवाच रामं कैकेयी वचनं भृशदारुणं। पुरा देवासुरे युद्धे पित्रा ते मम राघव। रक्षितेन वरौ दत्तौ सशल्येन महारणे। तत्र मे याचितो राजा भरतस्याभिषेचनम्। गमनं दण्डकारण्ये तव चाद्यैव राघव। यदि सत्यप्रतिज्ञं त्वं पितरं कर्तुमिच्छसि। आत्मानं च दरश्रेष्ठ मम वाक्यमिदं शृणु। सन्निदेशे पितुस्तिष्ठ यथानेन प्रतिश्रुतं। त्वयारण्यं प्रवेष्टव्यं
नववर्षाणि पञ्च च भरतश्चाभिषिच्येत यदेतदभिषेचनं तदर्थे विहितं राज्ञा तेन सर्वेण राघव सप्त सप्त च वर्षाणि दण्डकारण्यमाश्रितः अभिषेकविदं त्यक्त्वा जटाचीरधरो भव। इदं श्रुत्वा श्रीरामः कथयति एवमस्तु गमिष्यामि वनं वस्तुमहं तितः जटाचीरधरो राज्ञः प्रतिज्ञामनुपालयन् इदं तु ज्ञातुमिच्छामि किमर्थं मां महीपतिः नाभिनन्दति दुर्धर्षो यथा पूर्वमरिन्दमः मन्युर्न च त्वया कार्यो देवि ब्रूमि तवाग्रतः यास्यामि भव सुप्रीता वनञ्जीरजटाधरः। श्रीरामः सर्वथा सज्जीभूतं स्वपट्टाभिषेकं न्यायप्राप्तं किञ्चिदपि अगणयित्वा महाकष्टं वनवासम् अङ्गीचकार। तस्य उदारदर्शनम् अत्र अनुकरणीयम्। सोऽपि रामः कथं प्रस्थितः? अभिषेचनिकं भाण्डं कृत्वा रामः प्रदक्षिणं शनैर्जगामसापेक्षः दृष्टिं तत्राविचालयन् न चास्य महतीं लक्ष्मीं राज्यनाशोपकर्षति लोककान्तस्य कान्तत्वात् शीतरश्मेरिवक्षयः नवनङ्गन्तु कामस्य त्यजतश्च वसुन्धरां सर्वलोकातिगस्येव लक्ष्यते चित्तविक्रिया। श्रीरामः किञ्चिदपि मनोविक्रियाम् अधारयन् वनं प्रस्थितः। तञ्च वनवासप्रसङ्गं मात्रे भ्रात्रे भार्यायै पित्रे च कथमुक्त्वा तान् समाहितान् अकरोत् इति अत्र तस्य वचनं वर्तनं च अनुकरणीयं भवति। सुखदुःखे समे कृत्वा इति नीतिः अत्र। आत्मसंयमः महान् इति च अत्र व्यज्यते। महति कष्टे सम्प्राप्ते सर्वलोकातिगस्येव सर्वलोकातिगः यथा ईषदपि विक्रियां न लभते एवं आत्मस्थः इव श्रीरामः जगाम इति अत्र उच्यते। श्रीरामः लोकातिगः सन्नपि लोकव्यवहार कुशलः, राजनीतौ समर्थश्च। अग्रे भरतं प्रति श्रीरामस्य राज्यपालन विषयकः उपदेशः। कच्चिदर्थं विनिश्चित्य लघुमूलं महोदयं क्षिप्रमारभसे कर्म न दीर्घयसि राघव। कच्चिद्बलस्य भक्तं च
वेतनं च यथोचितं सम्प्राप्तकालं दातव्यं ददासि न विलम्बसे आयस्ते विपुलः कच्चिदल्पतरो व्ययः अपात्रेषु न ते कच्चित् कोशो गच्छति राघव अयञ्च सर्गः कच्चित् सर्गः इत्युच्यते। कृत्स्नाराजनीतिः शासनक्रमः इमौ अत्र श्रीरामेण भरतं प्रति निरूपितौ। एवञ्च अत्र काण्डे श्रीरामस्य वर्तनविशेषः, वाग्विशेषः, नयविशेषश्च रमणीयतया विजृम्भते। अरण्यकाण्डं श्रीरामादीनां दण्डकारण्यप्रवेशः, पञ्चवटीनिवासः, खरदूषणादिसंहारः, रावणेन कृतं सीतापहरणं, सीतान्वेषणं, जटायुमरणं, कबन्धसंहारः, शबरीसत्कारः, पम्पासरोवरगमनम् इति काण्डकथासारः। तत्र सीतापहरणार्थं साह्यं प्रार्थयमानं रावणं प्रति मारीचवचनं। रामो विग्रहवान् धर्मः साधुः सत्यपराक्रमः राजा सर्वस्य लोकस्य देवानामिव वासवः। शत्रुणा पराजितेन च मारीचेन रामः विग्रहवान् धर्मः इति प्रशस्तिः कृता इति अनुसन्धेयम् अत्र। सर्वभूतेष्वपि श्रीरामस्य आत्मौपम्यदर्शनं जटायोः मरणे श्रीरामस्य दुःखप्रकटनं, सीताहरणजं दुःखं न मे सौम्य तथा गतं यथा विनाशो गृध्रस्य मत्कृते च परन्तप। राजा दशरथः श्रीमान् यथाम्व महायशाः पूजनीयश्च मान्यश्च तथायं पतगेश्वरः। श्रीरामस्य सर्वभूतानुकंपा अत्र विद्यते। सर्वभूतानुकंपा हि वर्तनस्य पाकः भवति। सा च वर्तनस्य पराकाष्ठा। सीतान्वेषणार्थं प्रस्थितौ रामलक्ष्मणौ मतंगाश्रमं प्राप्तौ। तत्र शबर्या भक्त्या उपहृतं वन्यं फलं श्रीरामः गृहीत्वा भृशं सन्तुष्टः। शबर्यावचनं मया तु सञ्चितं वन्यं विविधं पुरुषर्षभा तवार्थे पुरुषौ व्याघ्र पम्पायास्तीरसम्भवम्। एवमुक्तः स धर्मात्मा शबर्या शबरीमिदं राघवः प्राह विज्ञाने तां नित्यमबहिष्कृताम्। अश्नामि प्रयतात्मनाम् इति गीतावचनं
अत्र स्मर्तव्यम्। काण्डे अस्मिन् दुष्टशिक्षणं शिष्टरक्षणं च श्रीरामस्य मननीयम्। किष्किन्धाकाण्डं रामलक्ष्मणयोः समीपे आञ्जनेयस्य आगमनं, सुग्रीवमैत्री, वालिवधः, कोटिशः कपीनाम् आगमनं, सर्वासु दिक्षु सीतान्वेषणार्थं वानरप्रेषणं, दक्षिणस्यां दिशि अङ्गदादीनां समुद्रतीरे स्थितिः, आञ्जनेयस्य समुद्रोल्लङ्घनार्थं सज्जीभवनम् इति काण्डकथासारः। रामलक्ष्मणौ द्रष्टुं समागतेन आञ्जनेयेन प्रोक्तानि वचनानि श्रुत्वा श्रीरामः आह नादृग्वेदविनीतस्य नागचर्वेदधारिणः नासामवेदविदुषः शक्यमेवं विभाषितुं नूनं व्याकरणं कृत्स्नम् अनेन बहुधा श्रुतं बहुव्याहरत अनेन न किञ्चिदपशब्दितं न मुखे नेत्रयोश्चापि ललाटे च भ्रुवोस्तथा अन्येष्वपि च सर्वेषु दोषः संविदितः क्वचित् अविस्तरमसन्दिग्धम् अविलम्बितमव्यथम् पुरस्थं कण्ठकं वाक्यं वर्तते मध्यमस्वरम् संस्कारक्रमसम्पन्नाम् अद्रुतामविलम्बिताम् उच्चारयति कल्याणीं वाचं हृदयहारिणीम् अनया चित्रया वाचा त्रिस्थानव्यञ्जनस्थया कस्य नाराध्यते चित्तम् उद्यतासेररेरपि एवं विधो यस्य दूतो न भवेत् पार्थिवस्य तु सिद्ध्यन्ति हि कथं तस्य कार्याणां गतयो नघा। आञ्जनेयस्य वचनानि श्रुत्वैव व्यक्तिपरीक्षा कुशलः श्रीरामः दूतः अयमेव भवितुम् अर्हति इति निर्णीय तस्य वाचः स्वरूपं दूतलक्षणं च उक्त्वा ईदृशे दूते सति को वा राजा नाशं प्राप्नुयात् तस्य समभिवृद्धिः भवत्येव इति निर्णीतवान्। अत्रैव आञ्जनेयः दूतः इति रामेण निर्णीतम्। यशस्विनः राज्ञः लक्षणं नाम व्यक्तिपरीक्षा, सा च श्रीरामस्य अत्यन्तं साधीयसी। अग्रे च वालिसुग्रीवयोर्युद्धे श्रीरामेण वाली हतः। तदा वालिनः आक्षेपान् उत्तरयन् श्रीरामः कथयति, सूक्ष्मः परमदुर्ज्ञेयः सतान्धर्मः प्लवङ्गमा हृदिस्थः सर्वभूतानाम् आत्मा वेद शुभाशुभम् त्वं तु धर्ममविज्ञाय केवलं रोषमास्थितः
विदूषयसि मां धर्मे पितृपैतामहे स्थितम् एवमुक्तस्तु रामेण वाली प्रव्यथितो भृशम् न दोषं राघवे दध्यौ धर्मेऽधिगतनिश्चयः। श्रीरामः वादिनः अधर्माचरणं प्रदर्श्य तेन आचरितस्य अधर्मस्य अयं राजदण्डः इत्युक्ते वाली राघवे दोषभावं त्यक्त्वा प्रायश्चित्तपरः अभवत्। धर्मे कृतनिश्चयानां स्वपापस्य अवगमो भवति इति अत्र नीतिः श्रीरामस्य। सीतान्वेषणकार्ये श्रीरामचन्द्रः सुग्रीवस्य साह्यं प्रार्थितवान्। कोटिशः वानराणाम् आगमनानन्तरं सुग्रीवस्य इदं वचनं यन्मन्यसे दरव्याघ्रा प्राप्तकालं तदुच्यतां त्वत्सैन्यं त्वद्वशे युक्तम् आज्ञापयितुमर्हसि इति। सुग्रीवस्य इदं वचनं श्रुत्वा श्रीरामस्य वचनं त्वमस्य हेतुः कार्यस्य प्रभुश्च प्लवगेश्वरा त्वमेवाज्ञापय विभो मम कार्यविनिश्चयम् त्वं हि जानासि मे कार्यं मम वीरण संशयः। सुग्रीवमेव वानरनायकम् इति कथयन् श्रीरामः सौजन्यम् अत्र दर्शयति। सौजन्यं हि यशो मूलम्। सुन्दरकाण्डम् आञ्जनेयस्य समुद्रोल्लङ्घनं, रावणगृहप्रवेशः, अशोकवने सीतायाः दर्शनं, सीतादेव्या सह सम्भाषणं, चूडामणिस्वीकारः, लङ्कादहनं, हनूमतः प्रत्यागमनं, युद्धसन्नाहः इति काण्डकथासारः। सीताया निश्चितं बुद्ध्वा हनूमान् मारुतात्मजः श्रोत्रानुकूलैर्वचनैः तदा तां सम्प्रहर्षयन्। आदित्यैव तेजस्वी लोककान्तः शशी यथा राजा सर्वस्य लोकस्य देवो वैश्रवणो यथा विक्रमेणोपपन्नश्च यथा विष्णुर्महायशाः सत्यवादी मधुरवाक् देवो वाचस्पतिर्यथा रूपवान् सुभगः श्रीमान् कन्दर्प इव मूर्तिमान् स्थानक्रोधे प्रहर्ता च श्रेष्ठो लोके महारथः। तथा आञ्जनेयेन श्रीरामस्य गुणाः अग्रे वर्ण्यन्ते। रूपदाक्षिण्यसम्पन्नः प्रसूतो जनकात्मजे तेजसादित्यसङ्काशः क्षमया पृथिवी समः बृहस्पतिसमो बुद्ध्या यशसा वासवोपमः रक्षिता जीवलोकस्य स्वजनस्य च रक्षिता रक्षिता स्वस्य वृत्तस्य धर्मस्य च परन्तपः। श्रीरामस्य गुणगणकथनं दासश्रेष्ठस्य आञ्जनेयस्य। तथा अग्रे रावणसभायां रामस्य पराक्रमोऽपि आञ्जनेयेन प्रकटीकृतः।
श्रीरामचन्द्रस्य सकलाः गुणाः आञ्जनेयेन सम्यक् गृहीताः। अतः सः विस्तरेण श्रीरामस्य गुणान् सीतायाः पुरतः प्रतिपादयति। एवं गुणगणभूषितः श्रीरामचन्द्रः। युद्धकाण्डं समुद्रे सेतुबन्धनं, विभीषणाभयप्रदानं, कपिसैन्यस्य लङ्काप्रवेशः, कपीनां राक्षसानां च घोरं युद्धं, राक्षसगणसंहारः, इन्द्रजित् कुम्भकर्णादीनां संहारः, श्रीरामेण रावणस्य वधः, सीतायाः अग्निप्रवेशः, विभीषणस्य पट्टाभिषेकः, अयोध्यां प्रत्यागमनं, श्रीरामपट्टाभिषेकः इति काण्डकथासारः। अस्मिन् काण्डे विभीषणस्य संग्रहे श्रीरामस्य औचित्यपरिज्ञानं स्फुटं दृश्यते। रावणं परित्यज्य समागतं अनुचरैर्युक्तं विभीषणं हन्तुं प्रवृत्तस्य सुग्रीवस्य वचनानुसारेण सर्वे वानरोत्तमाः शालानुद्यम्य शैलांश्च इदं वचनमब्रुवन् शीघ्रं व्यादिशनो राजन् वधायैषां दुरात्मनाम्। सानुचरं विभीषणं हन्मः इति वानराणां वचनं श्रुत्वा श्रीरामचन्द्रः सर्वेषां विभीषणसंग्रहे अभिप्रायं ज्ञातुमिच्छन् पृच्छति। सर्वे स्वाभिप्रायं प्रकाशयामासुः। अन्ते च श्रीरामः विभीषणसंग्रहः युक्तः इति प्रतिपादयन् एवं कथयति। सदुष्टो वाप्यदुष्टो वा किमेष रजनीचरः सूक्ष्मोऽप्यहितं कर्तुं मम शक्तः कथञ्चन। पिशाचान् दानवान् यक्षान् पृथिव्यां चैव राक्षसान् अङ्गुल्यग्रेण तान् हन्याम् इच्छन् हरिगणेश्वरा। सकृदेव प्रपन्नाय तव अस्मीति च याचते अभयं सर्वभूतेभ्यः ददाम्येतद्व्रतं मम। आनयैनं हरिश्रेष्ठा दत्तमस्याभयं मया विभीषणो वा सुग्रीव यदि वा रावणः स्वयं। विभीषणस्य स्वपक्षे संग्रहे श्रीरामस्य पर्यालोचनक्रमः विशिष्टः।
तथा स्वपराक्रमस्य काले प्रकटनं विरोधः अपि सात्विकः स्यादिति श्रीरामस्य अत्र नीति। युद्धे रावणस्य वधानन्तरं तस्य रावणस्य संस्कारं विधातुं विभीषणे चिन्तयति सति श्रीरामस्य वचनं मरणान्तानि वैराणि निर्वृत्तन्नः प्रयोजनं क्रियतामस्य संस्कारः ममाप्येष यथा तव ममाप्येष यथा तव। श्रीरामः शत्रौ अपि कथं प्रवर्तते स्म इति अत्र नीति। रावणवधानन्तरं सीतायाः अग्निप्रवेशार्थं प्रवृत्तिः। अग्निदेवेन सीतायां प्रत्यर्पितायां श्रीरामस्य इदं वचनम्। उवाच श्रेष्ठं रामो धर्मभृतां वरः अवश्यञ्चापि लोकेषु सीतापावनमर्हति। दीर्घकालोषिता हीयं रावणान्तः पुरे शुभा बालिशो बत कामात्मा रामो दशरथात्मजः इति वक्ष्यति मां लोकः जानकीमविशोध्य हि अनन्यहृदयां सीतां मच्चित्तपरिरक्षिणीम् अहमप्यवगच्छामि मैथिलीं जनकात्मजाम् इमामपि विशालाक्षीं रक्षितां स्वेन तेजसा रावणो नातिवर्तेत वेलामिव महोदधिः प्रत्ययार्थं तु लोकानां प्रजानां सत्यसंश्रयः उपेक्षे चापि वैदेहीं प्रविशन्तीं हुताशनं न हि शक्तस्तु दुष्टात्मा मनसापि हि मैथिलीं प्रदर्शयितुमप्राप्यां दीप्तामग्निशिखामिव। अयोध्यां प्रत्यागतस्य श्रीरामचन्द्रस्य महापट्टाभिषेकः संवृत्तः। रामराज्यं प्रपञ्चस्य आदर्शभूतम्। सर्वं मुदितमेवासीत् सर्वो धर्मपरोऽभवत् राममेवानुपश्यन्तो नाभ्यहिंसन् परस्परम् आसन् वर्षसहस्राणि तथा पुत्रसहस्रिणः निरामया विशोकाश्च रामे राज्यं प्रशासति। रामो रामो राम इति प्रजानामभवन् कथाः रामभूतं जगदभूत् रामे राज्यं प्रशासति। नित्यमूला नित्यफलाः तरवस्तत्र पुष्पिताः कामवर्षी च पर्जन्यः सुखस्पर्शश्च मारुतः। धर्ममूर्तेः श्रीरामचन्द्रस्य राज्यं कथम् आसीत् इति अत्र ज्ञायते। उत्तरकाण्डं श्रीरामस्य राज्यप्राप्तिः मुनीनाम् आगमनम् उपकथाः सीतापरित्यागः अश्वमेधयागः श्रीरामस्य शासनं लवकुशाभ्यां श्रीमद्रामायणस्य गानं सीताया भूप्रवेशः श्रीरामावतारसमाप्तिः रामायणप्रशंसा इति काण्डकथासारः। प्राप्तराज्यं रामम् अभिनन्दितुं ऋषयः समागताः।
तत्र इन्दजितः पराक्रमः विशेषेण प्रस्तुतः ऋषिभिः। तदा रामस्य वचनं कीदृशो वै प्रभावोऽस्य किं बलं कः पराक्रमः केन वा कारणेनैषः रावणादतिरिच्यते शक्यं यदि मया श्रोतुं न खल्व आज्ञापयामि वः यदि गुह्यं न चेद्वक्तुं श्रोतुमिच्छामि कथ्यताम्। श्रीरामस्य मुनीनां विषये विनयभावः पराक्रमि सार्वभौमस्यापि श्रीरामस्य सत्त्वगुणवतां विषये गौरवम् अत्र व्यज्यते। श्रीरामचन्द्रः लोकाराधनतत्परः। लोकः सर्वप्रथमः इति श्रीरामचन्द्रस्य निर्णयः। अत्र तस्य इदं वचनं सीतायाः परित्यागानन्तरं 4 दिवसाः सौम्या कार्यं पौरजनस्य च अकुर्वाणस्य सौमित्रे तन्मे मर्माणि कृन्तति आहूयन्तां प्रकृतयः पुरोधामन्त्रिणस्तथा कार्यार्थिनश्च पुरुषाः स्त्रियो वा पुरुषर्षभ पौरकार्याणि यो राजा न करोति दिने दिने संवृते नरके घोरे पतितो नात्र संशयः। श्रीरामस्य सीतापरित्यागोत्तरमपि राज्यशासने तीव्रम् अवधानं तस्य लोकाराधनतत्परतायाः व्यञ्जकम् इदम् अत्र अनुसन्धेयम्। मान्याः एवं भगवतः मर्यादापुरुषोत्तमस्य लोकाराधनधुरन्धरस्य श्रीरामचन्द्रस्य गुणस्तोमं स्मरन् इदं प्रवचनं श्रीरामचन्द्रपरब्रह्मणः पादारविन्दयोः प्रणिपत्य भक्त्या समर्पयामि। ओम तत्सत्। धन्यवादः महोदय। अवतारकालात् सहस्रेषु वर्षेषु अतीतेषु अपि न केवलं भारतीयैः अपि तु सर्वैः मानवैः ज्ञातव्याः आचरणीयाः च अनेके विषयाः भगवतः श्रीरामस्य कथायां सन्ति इत्येव वयं पुनः पुनः पश्यामः। अस्मान् सर्वान् उत्तमैः प्रेरणादायभिः वचनैः सम्यक् बोधितवन्तः नागराजवर्याः। तेभ्यः कृतज्ञतां व्याहरामि। भवतां बोधनं श्रुत्वा वयं सर्वे धन्याः। एषः कार्यप्रकल्पः बहूनां कार्यकर्तॄणां श्रमेण विना असम्भवः एव। तेभ्यः सर्वेभ्यः धन्यवादान् समर्पयामि। एतद् भाषणं सश्रद्धं श्रुतवद्भ्यः भवद्भ्यः सर्वेभ्यः अपि अनेकधन्यवादाः। इदानीं शान्तिमन्त्रम् उक्त्वा विरमामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः।